ओम श्री गुरुभ्यो नमः। हरिः ओम। अग्निम ईले पुरः हेतं यज्ञस्य देवं मृत्युजं होतारं रत्नधातामम् अग्निः पूर्वेभिर्षिभिर्यीड्याः नूतनैः उत सह देवान् आयः वक्षते अग्निना रयिम् अश्नवत् पोषं येव दिवे दिवे यशसं वीरवात् तमम् अग्नेयं यज्ञम् अध्वरं विश्वताः परिभूः असि सह इत देवेषु गच्छति अग्निः होता कविक्रातुः सत्यः चित्रश्रावः तमः देवः देवेभिः आगमत् यत् अंगादाशुषे त्वम् अग्ने भद्रं करिष्यसि तव इत तत् सत्यम् अंगिरः उपात्वा अग्ने दिवे दिवे दोषा वस्तः धिया वयं नमाः भरन्तः आइमसि राजन्तम् अध्वराणां गोपामृतस्य दीदेवीं वर्धमानं स्वेदमे सह नः पिता इव सूनवे अग्ने सुपायनः भव स च स्वनः स्वस्तगे वायो इति आयाहि दर्शता इमे सोमाः अरं कृताः तेषां पाहि श्रुधि हवं वायो इति उक्थेभिः जरन्ते त्वाम् अच्छादरिताराः सुत सोमाः अहः विदाः वायो इति तव प्रपृञ्चति धेना जिगाति दाशुषे उरुचि सोम पीतगे इन्द्रावायु इति इमे सुताः उपाप्रियाः भि आगतम् इन्दावः वाम् उशन्तिः वायो इति इन्द्राः च चेतसः सुतानां वाजिनी वसु इति वाजिनी वसु तौ आयातम् उपाद्रवत् वायो इति इन्द्राः च सुन्वतः आयातम् उपानिकृतं मक्षु इत्था धिया नरा मित्रं हुवे पूत दक्षं वरुणं च ऋषादासं धियं गताचीं साधन्त ऋतेन मित्रावरुणौ ऋत उधौ ऋत स्पृशा कतुं बृहन्तम् आशाचे इति कवि इति नः मित्रावरुणात् जातौ रुक्षया दक्षं दधाते इति अपसम् अश्विना यज्वारीः इशाः द्रवत्पानी इति द्रवात् पानी शुभाः पति इति पुरुभुजाचनस्तम् अश्विना पुरुदंससा नरा शवीर्या धिया धिष्ण्या वनातं गिराः दस्रा युवाकावः सुताः नासत्या वृक्तबर्हिषः आयातं रुद्रवर्तनी इति रुद्रवर्तनी इन्द्र आयाहि चित्रभानो इति चित्रभानो सुताः इमे त्वायवाः अन्वेभीतना पूतासाः धिया ईशितः विप्रज्योतः सुतवातः उपाब्रह्माणि वाघताः तूतूजानः उपाब्रह्माणि हरिवः सुते दधिश्वानः चनाः वोमासः चर्षणे धृतः विश्वे देवासः आगत दाश्वांसाः दाशुषाः सुतं विश्वे देवासाः अपतुराः सुतम् आगन्त तूर्णायः उस्राः इव स्वसाराणि विश्वे देवासाः अश्रिधाः ये हि मायासः अद्रुहाः मेधं जुषन्त वह्नायः पावका नः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः चोदगित्री सून्द्रतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महः अर्णाः सरस्वती प्राचेतयति केतुना धियाः विश्वाः विराजते स्वरूपकृत्नुम् ऊतगे सुदुघाम् इव गोदुहे जुहोमसि द्यवि द्यवि उपानः सवाना आगहि सोमस्य सोमपाः पिब गोदाः इत रेवताः मदाः अथ ते अन्तामानां विद्यामा सुमतीनां मानः अतिख्यः आगहि परा इहि विग्रम् अस्त्रतम् इन्द्रं पृच्छा विपः चितं यः ते सखिभ्यः आवरम् उत ब्रुवन्तो नः गिराः निः अन्यताः चित् आरत दधानाः इन्द्रे इत दुवाः उत नः सुभगान् अरिः वोचेयुः दस्मा कृष्टयाः श्यामा इत इन्द्रस्य शर्माणि आयीम् आशुम् आशवे भर यज्ञश्रियं मादानं पतयत् मन्दयत् शाखम् अस्यापि त्वा शतक्कतो इति शतक्कतो घनः वृत्राणाम् अभवः प्र आवः वाजेषु वाजिनं तं त्वा वाजेषु वाजिनं वाजयामः शतक्कतो इति शतक्कतो धनानाम् इन्द्रसातये यः राजः अवनीः महान् सुपारः सुन्वतः सखा तस्मै इन्द्राय गायत
आतु आयितानि सीदत इन्द्रम् अभिप्रागायत सखाजः स्तोम वाहसः पुरोत्तमं पुरूणाम् ईशानं वार्याणाम् इन्द्रं सोमे स च आसुते सः घनः योगे आभुवत् सः राये सः पुरं ध्यां गमात् वाजेभिः आसः नः यस्या संस्थेन वृण्वते हरीति समत् सुशत्रावः सुत पावने सुताः इमे सुचायः यन्ति वीतगे सोमासः दधि आशिरः त्वं सुतस्या पीतगे सद्यः वृद्धः अजायथाः इन्द्राज्येष्ठ्याय सुक्कतो इति सुक्कतो त्वा विशन्तो आशवाः सोमासः इन्द्रागिर्वणः शं ते सन्तो प्रचेतसे त्वां स्तोमाः अविवधन् त्वाम् उक्था शतक्कतो इति शताक्कतो त्वां वर्धन्तो नः गिराः अक्षेत ऊतिः शनेत इमं वाचम् इन्द्राः सहस्रनं यस्मिन् विश्वानि पौंस्या मानः मर्ताः अभिद्रुहन् तनूनाम् इन्द्रागिर्वणः ईशानः यवयावधम् युञ्जन्ते ब्रह्मम् अरुषं चरन्तं परितस्थुषाः रोचन्ते रोचनाद्वि युञ्जन्ति अस्या काम्या हरीयते विपक्षसार्थे शोणा धृष्णु इति नृवाहासा केतुं कृण्वन् अकेतवे पेशाः मर्याः अपेशते सम उषतभिः अजायथाः आत् आह स्वधाम् अनु पुनः गर्भत्वम् आईरिरे दधानाः नाम यज्ञिं विलोचित आरुजत्नुभिः गुहाचित् इन्द्रावह्निभिः अविन्धावुश्रियाः अनु देव इन्ताः यथा मतिम् अच्छावितत् वासुं गिराः महाम् अनुशता श्रुतम् इन्द्रेण संहि दृक्षासे संजग्मानः अभिभ्युषा मन्दु इति समानवर्चसा अनवद्यैः अभिद्युभिः मखः सहस्वत् अर्चते कनैः इन्द्रस्य काम्यैः अतः परिज्मन् आगहि दिवः वा रोचनात् अधि सम् अस्मिन् रिञ्जते गिराः इतः वा सातिम् इमहे दिवः वा पार्थिवात् अधि इन्द्रं महः वा रजाचः इन्द्रम् इत गाचिनाः बृहत् इन्द्रम् अर्केभिः अर्किनाः इन्द्रं वाणीः अनूषत इन्द्राः इत अर्योश्चा सम्मिश्लः आवचः युजा इन्द्राः वज्री हिरण्ययाः इन्द्राः दीर्घाया चक्षासे आसूर्यं रोहयत् दिवि विगोभिः अद्रिम् ऐरयत् इन्द्रावाजेषु नः अवसहस्रप्रधनेषु च उग्रः उग्राभिः भूतिभिः इन्द्रं वयं महधने इन्द्रम् अर्भे हवामहे युजं वृत्रेषु वज्रणं सः नः वशन् अमुं चरुं सत्रा दावन् अपावृधि अस्मभ्यम् अप्रातिष्कुतः तुञ्जे तुञ्जेये उतुत्तारे स्तोमाः इन्द्रस्य वज्रणाः न विन्धे अस्या सुस्तुतिं उषा यूथा इव वंशागः कृष्टिः यर्ति वोजासा ईशानः प्रातिष्कुतः यः एकाः चर्षणीनां वसूनाम् इरज्यति इन्द्राः पञ्चाक्षितीनाम् इन्द्रं वः विश्वताः परिहवामहे जनेभ्यः अस्माकम् अस्तु केवलः आ इन्द्रसानसिं रयिं स जित्वा आनं सदा सहं वर्षिष्ठम् ऊतये भर नीयेन मुष्टिहत्या निवृत्रारुणधामहे त्वा ऊतासहानि अर्वाता इन्द्रा त्वा ऊतासः आ वयं वज्रं घना ददीमहि जगेम संयुधि स्पृधाः वयं शूरेभिः अस्त्रभिः इन्द्रा त्वया युजा वयं ससह्याम प्रतन्यतः महान् इन्द्राः परः च नु महित्वम् अस्तो वज्रणे द्यौः न प्रथिना शवाः समोहे वा ये आशात नराः तोकस्य सनीतौ विप्रासः वाध्या जवाः यः कुक्षिः सोमपाता महासमुद्रः इव पिन्वाते उर्वीः आपाः न काकुदाः ये वा हि अस्य सुन्दता विरप्षि गोमातिमहि पक्वा शाखा न दास्ये ये वा हि ते विभूतयः भूतयाः इन्द्रमा सद्यः चित् सन्ति दास्ये काम्यास्तोमाः उक्षं च शंस्या इन्द्राय सोमपीतये इन्द्र आयिः मत्सि अन्धासः विश्वेभिः सोमपर्वभिः महान् अभिष्टिः वोजासा आयीं येनं सृजत सुते मन्दिम् इन्द्राय मन्दिने चक्रं विश्वानि चक्राय मत्स्वासु क्षिप्रा मन्दिभिः स्तोमेभिः विश्वचर्षणे स च येषु सवानेषु असृग्रम् इन्द्र ते गिराः पति त्वाम् उत अहासत अजोषाः वृषभं पतिं
संचोदया चित्रम् अर्वाक् राधाः इन्द्रावरेण्यम् असात् इत ते भू प्रभु अस्मान् सु तत्र चोदय इन्द्रारायेरभस्वतः तु विद्युम्न यशस्वतः सं गोमात् इन्द्रावाजवत् अस्मे इति पृथुश्रवाः बृहत् विश्व आयुः धेहि अक्षेतम् अस्मे इति धेहि श्रवाः बृहत् द्युम्नं सहस्रसातामम् इन्द्राताः रचिनीः ईशाः वसोः इन्द्रं वसोपतिं गेहिभिः गणन्ताः ऋक्मियं होमगन्तारम् ऊतये सुते सूतेनि ओकसे बृहत् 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 आयित अरिः इन्द्राय शूषम् अर्चति गायन्ति त्वा गायत्रिनाः अर्चन्ति अर्कम् अर्किनाः ब्रह्मणाः त्वा शतक्कतो इति शतक्कतो उत वंशम् एव येमिरे यत् सानोः सानम् आरोहत भूरि अस्पष्टकर्त्वं तत् इन्द्राः अर्थं चेतति यूचेन वृष्णिः येजति युक्ष्वा हि केशिना हरीति वृषाना कक्ष्या प्रा अथ नः इन्द्र सोमपाः गिराम् उपश्रुतिं चर आयहि स्तोमान् अभीश्वर अभिगृणीः आरुव ब्रह्मा च नः वसो इतिश्च इन्द्राः यज्ञं च वर्धय उक्षम् इन्द्राय शंसिं वर्धानं पुरुणिः सिधे शक्रः यथा सुतेषु नः रणात् सख्येषु च तम् इत सखित्वे ईमहे तं राये तं वीर्ये सः शक्रः उत नः शकत् इन्द्राः वसूदयामानः सुविवृतं सुनिः अजम् इन्द्रा त्वा दातम् इत यशाः गवाम् अपाव्रजं वृद्धि कृणुष्व राधाः द्रिवः नहि त्वा रोदासि इति उभे इति र्घायमानं हिन्वातः जैषाः स्वाहवतीः अपहातं गाः संगाः अस्मभ्यं धूनुः आश्रोतकर्णश्रुधि हवं नोचित् ददिष्वा मे गिराः इन्द्रास्त्वामम् इमं मम कृष्वा युजः चित् अन्तारं विद्माहि त्वा विषन्नतमं वाजेषु हवनसदम् अवनश्रुतं विषन्नतमस्य होमहे भूतिं सहस्रसातामाम् आतु नः इन्द्रकौशिका मन्दसानः सुतं पिब नव्यम् आयुः प्रासूतिरकृधि सहस्रसां ऋषिं परे त्वा गिरवणः गिराः इमाः भवन्तो विश्वताः वृद्ध आयुम् अनुवृद्धायः जुष्टाः भवन्तो जुष्टायः इन्द्रं विश्वाः अविवृधन् समुद्रव्याचसं गिराः रचितामं रचिनां वाजानां शतपातिं पतिं सख्ये ते इन्द्रवाजिनाः मा भेम शवसः पते त्वाम् अभिप्राणुनुमः जेतारम् अपराजितं पूर्वीः इन्द्रस्य रातयाः न विदस्यन्ति भूतयाः यदि वाजस्य गोमातः स्तोत्रभ्यः मह्मते मखं पुरां बिन्दुः युवा कमिः अमीत ओजाः अजायत इन्द्राः विश्वस्य कर्माणः धर्ता वज्री पुरस्तुतः त्वं वलस्य गोमातः अपावः द्रिवः बिलं त्वां देवाः बिभ्षः तुज्यमानातः आविशुः तव अहं शूरारातिभिः प्रति आयं सिन्धुं वदन् उपातिष्ठन्त गिरवणः विदुः ते तस्य कारवाः मायाभिः इन्द्रमायनं त्वं शुष्णम् अवातिरः मेधीराः तेषां शवांसि उतुतिर इन्द्रम् ईशानम् ओजासा अभिस्तोमाः अनूषत सहस्रं यस्य रातयाः उत वासन्ति भूयासीः अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सूक्तम् अग्निं हवेम भे सदा हवन्त विष्पतिं हव्यवाहं प्रियम् अग्ने देवान् यः आवह जज्ञानः वृक्तबर्हिषे असि होता नः ईड्याः तान् उषतः विबोधय यत् अग्ने यासि दूत्यं देवैः आसत्सि बर्हिषि घृत आहवनादिदिवः प्रति स्म ऋषातः दः अग्ने त्वं रक्षस्विनाः अग्निना अग्निः समिध्यते कविः गृहपातिः युवा हव्यवाट् जुः आस्यः कविम् अग्निम् उपास्तुहि सत्यधर्माणम् अध्वरे देवम् अमीव चातानं यः त्वाम् अग्ने अविहिपातिः दूतं देव सपर्यते तस्यास्मा प्रअविता भव यः अग्निं देव वीतये हविष्मान् विवासति तस्मै पावकां लय सः नः पावकादिदिवः अग्ने देवान् यः आवह उपायज्ञम् अविः च नः सः नः स्तवा नः आभर गायत्रेण नवीयसा रयिं वीरवातीम् इशम् अग्ने शुक्रेण शोतिषा विश्वाभिः देवहूतिभिः
मम स्तोमं जुषस्वानः सुप्सामिद्धा नः आवह देवान् अग्ने हविष्माते होतरिति पावका यक्षी च मधुमन्तं तनूनपात् यज्ञं देवेषु नः कवे अद्य कृणुहि वीतगे न राशंसं इह प्रियम् अस्मिन् यज्ञे उपाह्वये मधुजिह्वम् अभिकृतम् अग्ने सुखतामेऽर्थे देवान् ईलितः आवह उपायज्ञम् अविहीचानः सहानः स्तवानः आभर गायत्रेण नवीयसा रयिं वीरवातीं इशम् अग्ने शुक्रेण ज्योतिषा विश्वाभिदेवहूतिभिः इमं स्तोमं जुषस्वानः सुसामिद्धा नः आवह देवान् मधुमन्तं तनूनपात् यज्ञं देवेषु नः कवे अद्य कृणुहि वीतगे न राशंसं इह प्रियम् अस्मिन् यज्ञे उपाह्वये मधुजिह्वम् अभिकृतम् अग्ने सुखतामेऽर्थे देवान् ईलितः आवह चिहोता मनुः इतः स्तृणीता बर्हिः आनुषकघटपृष्ठं मनीषिणः यत्र अमृतस्य चक्षानं विश्रयन्तामृतवधाः द्वाराः देवीः असश्चताः अद्य नूनं च यष्टावे नक्तोषसा सुपेशासा अस्मिन् यज्ञे उपाह्वये इदं नः बर्हिः आसदे तासु जिह्वौ उपाह्वये होता आदादेव्या कवीति यज्ञं नः यक्षताम् इमम् इला सरस्वती मही तिस्रः देवीः मयः भुवाः बर्हिः सीदन्तो असिधाः यः त्वष्टारम् अग्र्यं विश्वरूपम् उपाह्वये अवासृजा वनस्पते देवादेवेभ्यः हविः प्रादातुः अस्तु चेतानं स्वाहा यज्ञं कृणोतन इन्द्राय यज्वानः गृहे तत्र देवान् उपाह्वये आयेभिः अग्ने द्वाः गिराः विश्वेभिः सोमपीतगे देवेभिः याहि यक्षी च आत्वा कन्वाः अहूषता गणन्ति प्राते धियाः देवेभिः अग्ने आगहि इन्द्रवायु इति बृहस्पतिं मित्रा अग्निं पूषणं भगम् आदित्यान् मारोतं गणं प्रावः भ्रियन्ते इन्दावः मत्सराः मातगिष्णवाः मध्वा द्रप्साः मद्वाः चमोषदाः ईलाते त्वाम् अवस्यवाः कण्वासः वृक्तबर्हिषः हविष्मन्तः अरं कृताः घटपृष्ठाः मनः युजाः ये त्वावहन्ति वह्नायः आदेवान् सोमपीतगे तान् यजत्रान् ऋतवधाः अग्ने पत्नी पतः कृधि मध्वाः सुजिह्वापाय ये यजत्राः ये ईड्याः ते पिबन्तो जिह्वया मधोः अग्ने वशाट् कृते अग्ने वशाट् कृते आकेयं सूर्यस्य रोचनात् विश्वान् देवान् उषः बुधाः विप्राः होता यः वक्षति विश्वेभिः सौम्यं मधु अग्ने इन्द्रेण वायुना पिबा मित्रस्य धामभिः त्वं होता मनुः हितः अग्ने यज्ञेषु सीदसि सः इमं नः अध्वरं यज युक्ष्वाहि अरुषीः रथे हरिताः देवरोहिताः ताभिः देवान् इह आवह इन्द्रा सोमं पिब ऋतुना त्वा विशन्तु इन्दावः मत्सरासाः तत् ओकसः मरोतः पिबात ऋतुना पोत्रात् यज्ञं पुनीतन योऽयं हि स्थासुदानवः अभियज्ञं गणेः नः ज्ञावाः नेष्टरिति पिब ऋतुना त्वं हि रत्नधाः असि साधया योनिषु त्रिषु परिभूषा पिब ऋतुना ब्राह्मणात् इन्द्रराधासः पिब सोमं ऋतून् अनु तव इत हि सख्यम् अस्त्रतं युवं दक्षं धृतवता मित्रा वरुणादुः दभं ऋतुना यज्ञम् आशाचे इति द्रविणः दाः द्रवेण सह ग्राव अस्तासः अध्वरे यज्ञेषु देवम् ईलते द्रविणः दाः ददातु नः वसूनि यानि शन्विरे देवेषु तावनामहे द्रविणः दाः पिपीषति जुहोता प्राचा तिष्ठत नेष्ट्रात् ऋतुभिः इष्यत यत् त्वा तुरीयं ऋतुभिः द्रवीणः दः यजामहे अधास्मानः दधिः भव अश्विना पिबातं मधुदीद्यग्नीति दीदि अग्नि शुचिव्रता ऋतुना यज्ञवाहसा
गारः पत्येन सन्त्या ऋतुना यज्ञनीः असि देवान् देवयते च आ त्वा वहन्तो हरायः विषाणं सोम पीतये इन्द्र त्वा सूरचक्षुषः इमाः धानाः घृतास्नुवाः हरीति इह उपावक्षतः इन्द्रं सुखतामेऽर्थे इन्द्रं प्रातः हवामहे इन्द्रं प्रयति अध्वरे इन्द्रं सोमस्य पीतये उपानः सुतम् आगहे हरिभिः इन्द्रकेशिभिः सुते हि त्वा हवामहे सः इमं नः स्तोमम् आगहि उपा इदं सवानं सुतं गौरः न त्रिषितः पिब इमे सोमासः इन्दावः सुतासाः अधिबर्हिषि तान् इन्द्रासः च पिब अयं ते स्तोमाः अग्र्यः हृदयस्पृकस्तोषं तामः अथ सोमं सुतं पिब विश्वम् इत सवानं सुतम् इन्द्राः मदाय गच्छति वृत्राः सोमपीतये कामम् आपृणगोभिः अश्वैः शतक्रतो इति शतक्रतो स्तवामा त्वासु आध्याः इन्द्रावरुणयोः अहं सम्राजोः अवाह आवृणे तानः म्लातः ईदृशे गन्ताराहि स्थः अवासे हवं विप्रस्याम वातः धर्तारा चर्षणीनाम् अनुकामं तर्पयेथाम् इन्द्रावरुणा रायः तावां नेदिष्ठम् ईमहे युवाको हि सचीनां युवाको सुमतीनां भूयाम वाददावनाम् इन्द्राः सहस्रदावनां वरुणः शंस्यानां कतुः भवति मुख्याः तयोः इत अवासा वयं सनेमानि च धीमहि स्यात् उत प्रेचानम् इन्द्रावरुणा वाम् अहं हुवे चित्राय राधासे अस्मान् सुजिज्ञुषाः कृतम् इन्द्रावरुणा नो वां सिसा सन्ति शोधीषु अस्मभ्यं शर्मा यच्छतम् प्रावाम् अश्नोतो सुस्तुतिः इन्द्रावरुणायां हुवे यां हृदाथे इति सदा स्तोतिं सोमानं स्वरानं कृणुहि ब्रह्मणः पते कक्षीवन्तं यः औषधः यः रेवान् यः अमे वाहावसोवित् पुष्टिवर्धानः सः नः शक्तो यः तुरः मानः शंसाः रार्षः धूर्तिः प्रणाकमर्त्यस्य रक्षा नः ब्रह्मणः पते सः घावीरः न ऋष्यते यम् इन्द्राः ब्रह्मणः पतिः सोमाः हिनोति मर्त्यं त्वं तं ब्रह्मणः पते सोमाः इन्द्राः च मर्त्यं दक्षिणा पातु अम्हासः सदा सः पतिम् अद्भुतं प्रियम् इन्द्रस्य काम्यं सनिं मेधाम् अयासिषं यस्मात् ऋतेन सिद्ध्याति यज्ञः विपः चिताः च न सः धीनां योगम् इन्वति आतर्ध्नोति अभिकृतिं प्राञ्चं क्नोति अध्वरं होत्रा देवेषु गच्छति नराशंसं धृष्टामम् अपश्यं सप्पथाः तं दिवहानासत्मखसं प्रतीत्यं चारुम् अध्वरं गोपीछाय प्राहूयसे मरुतुभिः अग्ने आगहि न हि देवः न मर्त्याः महः तव क्रतुं परः ये महः रजासः विदुः विश्वे देवाताः अद्रुहाः ये उग्राः अर्कम् आनृचुः अनादृष्टासः वोजासः ये शुभ्राः घोरवर्पसः सुक्षत्रासाः ऋषादासः ये नाकस्य अधिरोचने दिवि देवासाः आसाते ये ईङ्खयन्ति पर्वतान् तिरः समुद्रम् अर्णवम् आये तन्वन्ति रश्मिभिः तिरः समुद्रम् ओजसा अभित्वा पूर्वपीतके सृजामि सौम्यं मधु अयं देवाय हरिः ओम्।